श्रीनारायण कृतं शिवस्तवः तारकासुर संत्रास दावानल समावृताः शिवनाम सुधा सारहे शीतलाः स्मः किलाधुना कथस्मृतो महादेवः संसाराग्नि विनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परम् सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेवनः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तेश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः सशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधुसूते मुहुः इदेन सुरधेनुभिन मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रासदावानलसमावृताः शिवनाम सुधा सारहे शीतलाः स्मः किलाधुना कथस्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेवनः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं
शरण्यं शरणं प्राप्ताः प्राप्तेश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः सशाङ्करद्वारविचारसागरः नशाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपण्यसङ्घविभवे अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं दैवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधुसूते मुहुः इदेन सुरधेनुभिः न मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रासदावानलसमावृताः शिवनामसुधासारेः शीतलाः स्मः किलाधुना कथस्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेवपदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तेश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः सशाङ्करद्वारविचारसागरः नशाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपण्यसङ्घविभवे अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं दैवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधुसूते मुहुः इदेन सुरधेनुभिः न मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रासदावानलसमावृताः
शिव नाम सुधा सार है, शीतला हस्म किला धुना, कथा स्मृतो महादेव संसाराग्नि विनाशक, अकस्माद धुना दीनान अस्मान पालयितुं परम, सकृपालुर नीलकंठ सर्वकंटक नाशक, करोति मंगलम नित्यम क्षणार्धेनापि वा स्मृतः, प्रतिक्षणम महादेव चरणस्मरणादरा, हाराः परमुदारास्ते न संसार भयातुरः, त एव धन्या मान्याश्च धरणी मंडले मुहुः, ये स्मरन्ति महादेव मुमालिंगित विग्रहम्, अहो महदिदं भाग्यं सौभाग्य निधिरेवनः, गौरी धवो धुना साधु धारारूपेण संस्मृतः, महादेव पदाम्भोज भृंगमंगम सुमंगलम, तनूत्तमांगमुत्तंगम मुहुः तत्प्रणतम मुदा, हरं परात्परतरं तं महानंद सागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानंदतां ययुः, ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं, शरण्यं शरणं प्राप्ताः प्राप्तेश्वर्य महोत्सवाः, यद्वारगाः तुंगतुरंगकोटयो यद्वारिमत्ते भसमोहकोटयः, तद्वारपालाय नमो नमो नमः, सशांकरद्वार विचार सागरः, न शाम्भवानाम शुभम कदाचित ते शोभनानाम सदनम सुखानाम, त एव धन्यः पृथ्वी तलेस्मिन् मान्यः सुराणां च नरेश्वराणां, अस्माकं कृत पण्य संघ विभवे अद्याधुना शंकरे, भक्ति ही काचन सापि मेरु सदृशं सूते धने निर्धना, स्मृत्वां तं सकृदप्यपार धनभू सौभाग्यवंतस्ततः, संतः केपि किलांत कांत कल सत्पादाम्बुजाराधकाः, संपूर्ण कामं परमं प्रकामं निर्दग्ध कामं गिरिजार्धवामं, धृतार्ध सोमं समवाम सोमं देवोत्तमं देवत सार्वभौमं, कृतं किमपि यत् पुरा शिवपदाम्बुजाराधनं, तदेतदधुना सुखं किमपि साधु सूते मुहुः, इदेन सुरधेनुभिन मणिनापि कल्पद्रुमेः, सुधानिधि निमज्जनेः अपितु केवलं ते नमः, तारकासुर संत्रास दावानल समावृता, शिव नाम सुधा सार है शीतला हस्म किला धुना, कथा स्मृतो महादेव संसाराग्नि विनाशक, अकस्माद धुना दीनान अस्मान पालयितुं परम, सकृपालुर नीलकंठ सर्वकंटक नाशक, करोति मंगलम नित्यम क्षणार्धेनापि वा स्मृतः, प्रतिक्षणम महादेव चरणस्मरणादराः, हाराः परमुदारास्ते न संसार भयातुरः, त एव धन्या मान्याश्च धरणी मंडले मुहुः, ये स्मरन्ति महादेव मुमालिंगित विग्रहम्, अहो महदिदं भाग्यं सौभाग्य निधिरेवनः, गौरी धवो धुना साधु धारारूपेण संस्मृतः, महादेव पदाम्भोज भृंगमंगम सुमंगलम, तनूत्तमांगमुत्तंगम मुहुः तत्प्रणतम मुदा, हरं परात्परतरं तं महानंद सागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानंदतां ययुः, ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं, शरण्यं शरणं प्राप्ताः प्राप्तेश्वर्य महोत्सवाः, यद्वारगाः तुंगतुरंगकोटयो
यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः। सशांकरद्वार विचार सागरः नशाम्भवानामशुभं कदाचित् तेशोभनानां सदनं सुखानां। त एव धन्यः पृथ्वीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणां। अस्माकं कृतपण्यसङ्घविभवे अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः। स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः। सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं दैवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधुसूते मुहुः। इदेन सुरधेनुभिन मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः। तारकासुरसन्त्रासदावानलसमावृताः शिवनामसुधासारेः शीतलाः स्मः किलाधुना कथस्मृतो महादेवः संसाराग्निविनाशकः। अकस्मादधुना दीनान् अस्मान् पालयितुं परं सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः। करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः। हाराः परमुदारास्ते न संसारभयातुरः। त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम्। अहो महदिदं भाग्यं सौभाग्यनिधिरेवनः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः। महादेवपदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः। ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तेश्वर्यमहोत्सवाः। यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः। सशाङ्करद्वारविचारसागरः नशाम्भवानामशुभं कदाचित् तेशोभनानां सदनं सुखानां। त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम्। अस्माकं कृतपण्यसङ्घविभवे अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः। स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः। सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं दैवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधुसूते मुहुः। इदेन सुरधेनुभिन मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः। तारकासुरसन्त्रासदावानलसमावृताः शिवनामसुधासारेः शीतलाः स्मः किलाधुना कथस्मृतो महादेवः
संसाराग्नि विनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परम् सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेवनः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तेश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः सशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपण्यसङ्घविभवे अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं देवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिः न मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रासदावानलसमावृताः शिवनामसुधासारेः शीतलाः स्मः किलाधुना कथस्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परम् सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेव मुमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेवनः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृङ्गमङ्गं सुमङ्गलं तनूत्तमाङ्गमुत्तङ्गं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तेश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः
सशांकर द्वार विचार सागर नशां भवानाम अशुभम कदाचित ते शोभनानाम सदनम सुखानाम त एव धन्यः पृथ्वी तलेस्मिन् मान्यः सुराणाम च नरेश्वराणाम अस्माकं कृत पण्य संघ विभवे अद्याधुना शंकरे भक्ति ही काचन सापि मेरु सदृशं सूते धने निर्धना स्मृत्वां तं सकृदप्यपार धनभू सौभाग्यवंतस्ततः संतः केपि किलांतकांतकल सत्पादाम्बुजाराधकाः संपूर्ण कामं परमं प्रकामं निर्दग्ध कामं गिरिजार्धवामं धृतार्ध सोमं समवाम सोमं देवोत्तमं देवत सार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिन मणिनापि कल्पद्रुमेः सुधा निधि निमज्जनेः अपितु केवलं ते नमः तारकासुर संत्रास दावानल समावृता शिव नाम सुधा सारे शीतला हस्मह किलाधुना कथ स्मृतो महादेव संसाराग्नि विनाशक अकस्मादधुना दीनान अस्मान् पालयितुं परम सकृपालुर्नीलकंठ सर्वकंटकनाशक करोति मंगलम नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसार भयातुरः त एव धन्या मान्याश्च धरणी मंडले मुहुः ये स्मरन्ति महादेव मुमालिंगित विग्रहं अहो महदिदं भाग्यं सौभाग्य निधिरेवनः गौरी धवोधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृंगमंगम सुमंगलं तनूत्तमांगमुत्तंगं मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानंद सागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानंदतां ययुः ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तेश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारि मत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः सशांकरद्वार विचार सागरः नशां भवानाम अशुभं कदाचित ते शोभनानां सदनं सुखानां त एव धन्यः पृथ्वी तलेऽस्मिन् मान्यः सुराणां च नरेश्वराणां अस्माकं कृत पण्य संघ विभवे अद्याधुना शंकरे भक्ति ही काचन सापि मेरु सदृशं सूते धने निर्धना स्मृत्वां तं सकृदप्यपार धनभू सौभाग्यवंतस्ततः संतः केपि किलांतकांतकल सत्पादाम्बुजाराधकाः संपूर्ण कामं परमं प्रकामं निर्दग्ध कामं गिरिजार्धवामं धृतार्ध सोमं समवाम सोमं देवोत्तमं देवत सार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधु सूते मुहुः इदेन सुरधेनुभिन मणिनापि कल्पद्रुमेः सुधा निधि निमज्जनेः अपितु केवलं ते नमः तारकासुर संत्रास दावानल समावृता शिव नाम सुधा सारे शीतला हस्मह किलाधुना कथ स्मृतो महादेव संसाराग्नि विनाशक अकस्मादधुना दीनान अस्मान् पालयितुं परम
सकृपालुर नीलकंठः सर्वकंटक नाशकः करोति मंगलम नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसार भयातुरः त एव धन्या मान्याश्च धरणी मंडले मुहुः ये स्मरन्ति महादेव मुमालिंगित विग्रहं अहो महदिदं भाग्यं सौभाग्य निधिरेवनः गौरी धवोधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृंगमंगम सुमंगलम तनूत्तमांगमुत्तंगम मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानंद सागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानंदतां ययुः ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तेश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः सशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपण्यसङ्घविभवे अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं दैवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधुसूते मुहुः इदेन सुरधेनुभिन मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः तारकासुरसन्त्रासदावानलसमावृताः शिवनामसुधासारेः शीतलाः स्मः किलाधुना कथस्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परम् सकृपालुर्नीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हाराः परमुदारास्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणी मण्डले मुहुः ये स्मरन्ति महादेव मुमालिंगित विग्रहं अहो महदिदं भाग्यं सौभाग्य निधिरेवनः गौरी धवोधुना साधु धारारूपेण संस्मृतः महादेव पदाम्भोज भृंगमंगम सुमंगलम तनूत्तमांगमुत्तंगम मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतां ययुः ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्दिदं शरण्यं शरणं प्राप्ताः प्राप्तेश्वर्यमहोत्सवाः यद्वारगाः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमोहकोटयः तद्वारपालाय नमो नमो नमः सशाङ्करद्वारविचारसागरः न शाम्भवानामशुभं कदाचित्
ते शोभनानां सदनं सुखानां त एव धन्यः पृथ्वी तलेऽस्मिन् मान्यः सुराणां च नरेश्वराणां अस्माकं कृतपण्यसङ्घ विभवे अद्याधुना शङ्करे भक्तिः काचन सापि मेरुसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकल सत्पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामं धृतार्धसोमं समवामसोमं देवोत्तमं दैवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधुसूते मुहुः इदेन सुरधेनुभिन मणिनापि कल्पद्रुमेः सुधानिधि निमज्जनेः अपि तु केवलं ते नमः।